अमरकोशः। राजाराट् पार्थिवक्ष्माभृत् नृपभूपमहीक्षितः उपाध्यायोऽध्यापकोऽथ स्यान्निषेकादिकृद्गुरुः। क्लीबे घ्राणं गन्धवः घोणा नासा च नासिका लोचनं नयनं नेत्रम् ईक्षणं चक्षुरक्षिणी। कर्णशब्दग्रहौ श्रोत्रं श्रुतिस्त्रीश्रवणौ श्रवः। द्विरेफपुष्पलिड्भृङ्ग षट्पदभ्रमरालयः। मनुष्या मानुषा मर्त्या मनुजा मानवा नराः। दैवं दिष्टं भागधेयं भाग्यं स्त्रीनियतिर्विधिः। प्रवीणे निपुणाभिज्ञ विज्ञनिष्णातशिक्षिताः। यज्ञः सवोध्वरो यागः सप्ततन्तुर्मखः क्रतुः। कुबेरस्त्र्यम्बकसखो राजराजो धनाधिपः। वनीयको याचनको मार्गणो याचकार्थिनौ। अयनं वर्त्म मार्गाध्व पन्थानः पदवी श्रुतिः। भटायोधाश्च योद्धारः सेना रक्षास्तु सैनिकाः। स्यान्निद्राशयनं स्वापः स्वप्नः संवेश इत्यपि। बुद्धिर्मनीषाधिषणा धीः प्रज्ञा शेमुषीमतिः। मुत्प्रीतिः प्रमदो हर्षः प्रमोदामोदसम्मदाः। व्याहार उक्तिर्लपितं भाषितं वचनं वचः। रिपौ वैरिसपत्नारी द्विषद्वेषणदुर्हृदः। कौलेयकः सारमेयः कुक्कुरो मृगदंशकः। कदर्ये कृपणक्षुद्र किं पचानमितं पचाः। सुन्दरं रुचिरं चारु सुषमं साधुशोभनं। मलीमसन्तु मलिनं कच्चरं मलदूषितं। प्रभूतं प्रचुरं प्राज्यम् अदभ्रं बहुलं बहु। समग्रं सकलं पूर्णम् अखण्डं स्यादनूनके। आत्मजस्तनयः सूनुः सुतः पुत्रस्त्रियां त्वमी। कृतान्तो यमुना भ्राता शमनो यमराड्यमः। घस्रो दिनाहनीवातु क्लीबे दिवसवासरौ। राक्षसः कौणपः क्रव्यात् क्रव्यादोस्रप आशरः। शम्भुरीशः पशुपतिः शिवः शूली महेश्वरः। अभ्रं मेघो वारिवाहस्तडित्वान् वारिदोऽम्बुभृत्। पृथुरो मत्स्यो मीनो वैसारिणोऽण्डजः। नभोऽन्तरिक्षं गगनम् अनन्तं सुरवर्त्मखम्। स्त्रीयोषिदङ्गनायोषा नारी सीमन्तिनी वधूः। त्र्यश्वथो जगती लोको विष्टपं भुवनं जगत्। संवत्सरो वत्सरोऽब्दो हायनो स्त्रीशरत्समाः। श्वश्रेयसं शिवं भद्रं कल्याणं मङ्गलं शुभम्।